सुरासुराधितदिव्यपादुकम् चराचरान्तस्थितभूतनायकम् विराजमाननानामदिदेशिकम् वराभयालङ्कृतपनिमाश्रये वारसनस्थं मणिकान्तमुज्ज्वलम् करम्भुजोपधविभूतिभूषणम् स्मरायुधकारमूढरविग्रहम् स्मरामि शास्त्रम् अनाथरक्षकम् स्मराधिसङ्गीतरसानुवर्धनम् स्वराजकोलाहलदिव्यकीर्तनम् धाराधरेन्द्रोपरि नित्यनर्तनम् किरातमूर्तिं कलये महद्धनम् निरामयानन्दधयापयोनिधिं परात्परं पावनभक्तसेवाधिं राधिविच्छेदनवैद्युताकृतिं हरीशभाग्यात्मजमाश्रयाम्यहम् हरीन्द्रमातङ्गतुरङ्गमासनम् हरेन्द्रभस्मासनशङ्करात्मकम् किरीटहारङ्गधकङ्कणोज्ज्वलम् पुरातनं भूतपतिं भजाम्यहम् वरप्रधां विश्वावसीकृत्याकृतिम् सुरप्रधानं शबरिगिरीश्वरम् उरुप्रभं कोटिदिवाकरप्रभं गुरुं भजेऽहं कुलदैवतां सदा आरण्यसार्दूलमृगाधिमोदकम् आरण्यवर्णं जडेकनायकं तरुण्यसमद्निलयं सनातनं कारुण्यमूर्तिं कलये दिवानीसम् दुरन्ततपत्रयपापविमोचकं निरन्तरानन्दगतिप्रदायकं परं तापं पाण्ड्यान्यपालबालकं चिरन्धानां भूतपतिं तमाश्रये वरिष्ठमीशं शबरारिगिरेश्वरो वरिष्ठम् इष्टपदम् इष्टदैवतम् अरिष्टदुष्ग्रहं शान्तिधाम गरिष्ठमष्टपदवेत्रम् आश्रये सरोजशङ्खाधिगाधाविरजितं करम्भुजानेकमहोज्ज्वालायुधम् शिरस्थमाल्यं शिखिपिञ्चशेखरम् पुरस्थितं भूतपतिं समाश्रये